Namaste devotees. Today it is the world famous Puri Jagannath Rath Yatra. Before Rath Yatra on Snana Purnima, Lord Jagannath and his brother Lord Balram as well as his sister Lord Subhadra take divine bath, and due to this bath all three deities fall sick and temple is closed for 14 days, and all three deities are treated according to Ayurvedic system of medicine. And on 15th day, Lord Jagannath along with his brother and sister come out of the temple to see his devotees and to visit his Masi, that is Mother Gundicha's house. And this festival is called as Sri Jagannath Rath Yatra. On this auspicious day, let's listen to a very powerful Jagannath mantra. By listening to this mantra today in the morning and evening for 108 times each, difficulties will not come near the devotees. Moksha will be obtained, protection will be obtained, and money problems will be solved as soon as possible. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः, यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः, यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः, यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः, यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः, यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः, यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः, यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः, यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः, यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः, यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः, यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः, यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः, यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः, यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः, यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः, यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो। अनाथस्य जगन्नाथ नाथस्त्वं मे न संशयः। यस्य नाथो जगन्नाथस्तस्य दुःखं कथं प्रभो।